अङ्गम् हरे पुलक भृङ्गाङ्गनेव मुकुला भरणं तमालम् अङ्गीकृताखिल विभुतिरपाङ्गलीला माङ्गल्य दासु मम मङ्गल देवतायः मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्र पाप्रणिहितानि गता गतानि माला दृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागर सम्भवायः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्द कन्दमनिमेषमनङ्गतन्त्रम् आके करस्थितकनीनिकपक्ष्मनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायः बाहन्तरे मधुषितश्रितकौस्तु भेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः कालाम्बुदाळि ललितोरसि कैटभारे धाराधरे स्फुरति या तडिदङ्गने वा मातुः समस्त जगतां महनीय मूर्ति भद्राणि मे दिशतु भार्गवनन् न्दनायः प्राप्तं पदं प्रथमतः खलु यत् प्रभावान् माङ्गल्य भाजि मधुमाथिनी मन्मथेन मय्यापते तदीह मन्थरमीक्षणार्थम् मन्दालसं चमकरालय कन्यकायः विश्वामरेन्द्र पद विभ्रम दान दक्षम् आनन्द हेतुरधिकं मुरविद्विषोऽपि ईषन्निषिदतु मयि इष्टाविशिष्टमतयोपीयया दयार्द्र दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टि पुष्टिं कृशिष्ट मम पुष्कर विष्टरायः दयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरम् नारायण प्रणयिनी नयनाम्बु धीर्देवतेति गरुड सुन्दरीति शाकम्भरीति शशिशेखर वल्लभेति स्थित प्रलय कैलिषु संस्थिताये तस् नमस्त्रिभुवैक गुरोस्तरु्युत नमोस्तु शुभ कर्म फल प्रसुत्यमोस्तु तो रमणीय गुणाणवाय शक्त नमोस्तु तो शतपत्र केतनाये पुष्ट नमोस्तु पुरुषोत्तम वल्लभाये नमोस्तु नालिकनाये नमोस नमोस नमोस्तु दुग्धो भूम्ये नमोस्तु सोमामृत नमोस्तु नारायण वल्लभाये नमोस्तु हेमाबुज पीठिकाये नमोस्तु மண்டல நாயிகாயை, நமோஸ்து தேவாதிதையா பராயை, நமோஸ்து சாரங்காயு नमोस्तु दे्यृगुनंदनाय नमोस्तु विष्णुरसी नमोस्तु लक्ष्म कमलाये नमोस्तु दामोदर वल्लभाय नमोस्तु कांत्यमेक्षण नमोस्त भूत भुवन प्रसुत्य नमोस्त नमोस्तु भीरर्चिताय नमोस्तु नंदात्मज वल्लभाय संपत्कराणि सकलेन्द्रिय नंदना साम्राज्य दान विभवा सरो व्द्दना दुरीता हरणोद्यता मेतर निशंकल मे यत्कटाक्षसमुपासनाविधि सेवकस्य सकलार्थसम्पद सन्तनोति वचनाङ्गमानसै त्वां मुरारि सरसिज सरोजहस्ते सरोज हस्ते भगवति हरिवल्लभे मनोज्ञे त्रिभुवन भूति करि प्रसीद मह्यम् दिग्धस्ति भी कनक कुम्भमुखावसृष्ट विमल चारु जलप्लुताङ्गिम् प्रातर्नमामि जगतां जननीम शेष लोकाधिनाथ गृहिणीमृताब्धिपुत्रिम् कमले कमलाक्ष वल्लभे त्वम् करुणा पुरतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनाम् प्रथमम् पात्रम कृत्रिमम् ण्डयायः देवी प्रसीद जगदीश्वरी लोकमातः कल्याणगात्रिकमलेक्षणजीवनाथे दारिद्रभीतिहृदयं शरणागतं माम् आलोकय प्रतिदिनं सदयैरपाङ्गैः स्तुवन्ति ये स्तुतिभिरमूभिरन्वहं त्रयिमयीं त्रिभुवनमातरं रमाम् गुणाधिका गुरुतर भाग्यभागिनो भवन्ति ते भुवि